महासुरौ नन्दगोपगृहे जाता यशोदागर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरत्यभिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्ताश्च दानवान् भक्षयन्त्याचतानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाढिनी कुसुमोपमाः ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः सुबन्धो व्याहरिष्यन्ति सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्यामनावृष्ट्यामनन्धते मुदिः संस्मृता भूमौ सम्भविष्याम्ययोनिजा ततश्च तेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजा शताक्षीमिति मां सदा ततोऽहमखिलं लोकमात्मदेहसमुद्भवे भविष्यामि पुराचातैरावृष्टे प्राणधारदैः शाकं धरीति जिह्नातिं यदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरम् दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं धृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां कारणात् तदा मां मुनयः सर्वे तुष्यन्त्यानन्दमूर्तय भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदारुणास्य त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्येयषट्पदं त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरम् भ्रामरीति च मां लोकाः सदा घोष्यन्ति सर्वदा इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदा ववीर्याहं करिष्याम्यरिसंक्षयम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये नारायणी स्तुतिर्नाम एकादशोऽध्यायः। ॐ श्री महादेवी नमः। अंगं हरे पुलगभूषणमाश्रयन्ते गङ्गाधरेव मुकुलाभरणं समानम् अङ्गे कृताखिलविभूतिरपाङ्गलेया माङ्गल्यदास्तु मम मङ्गलदेवताय मुग्धा मुहुर्विदधते वदने मुरारे प्रेमस्य पापनिहितानि गदागदानि मालादृशोर्मधुगरीव महोत्वलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविक्षमदादक्षमानन्द केतुरभिगम् मुरविद्युषोऽपि केशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दीवरोदरसहोदरविन्दिनाय
मुकुन्दम् आनन्दकन्दमनिवेशमनङ्गतन्तम् आकेतरस्थितकनीरिकपक्ष्मनेत्रम् भूते भवे मम भुजङ्गशयाङ्गदाय गाहन्तरे मधुधिर श्रिरकौस्तुभेया हारावलेव हरिवीरमये विभाति कामप्रदा भगवतोऽपि कराक्षमाला कल्याणमावहतु मे कमलालयाय कालामुदानि ललितोरपि कैरभारे धाराधरे पुरदिया सरिरङ्गदेव मातुसमस्तजगता महनीयमूर्ते भद्राणि मे विशतु भागवनन्दनाय प्राप्तं पदं प्रथमदः खलु यत्र भावान् माङ्गल्यभाजिमधुमाधिः मन्मथेन मय्यापदे तदिदमन्थरवीक्षणार्थम् मन्दानसं च मकरालय संयताय दद्यादयानुभवनो द्रविणाम्बुधारा अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म कर्ममवरीय शिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाह इष्टाविचित्रमतयोऽपि यया दयार्द्रम् दृष्ट्या त्रिविष्टपदम् सुलभं लभन्ते दृष्टिप्रविष्टकमलोदर दीप्तिरिष्टा पुष्टिं कृषीष्ट मम पुष्करविष्टराय ये देवदेवी गरुडध्वजसुन्दरीति शाकम्भरीति सतिशेखर वल्लभेति सृष्टिस्थितिप्रलयकेलिश्रुतं चिरायै सत्यै नमः त्रिभुवनैः गुरोस्तरुण्यै श्रुत्यै नमो